पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतयः पुण्यादुःस्वप्ननाशनः वीरः रक्षणः नन्तश्रीसितमन्योपयामः चतुरस्रो विपुलात्मा दिशो दिशः अनादिपूर्वो लक्ष्मी सुवीरो आधारनिलयो दाता पुष्पाशा प्रजागरः पूतः सर्वदाचारः प्राणरामनः प्रमाणं प्राणनिलयो प्राणदुर्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराजयः गुरुः सविता प्रविज्ञाको यज्ञवाहनः यज्ञपुत्रयज्ञकृतेज्ञे यज्ञभुक्यज्ञसाधनः यज्ञाचक्रुत्यज्ञपुत्रमन्नमन्नाथ एव च आत्मयोनिसो यज्ञातो वैकानः सामगायनः देवकी नन्दनः सच्चाचिते शाङ्गे चक्रे चक्रे च नन्दके श्रीमन्नारायणो नमाले गते शाङ्गे चक्रे चक्रे इति दम्केतनेस्य केशवस्य महात्मनः नाना सहस्रं दिव्यानामशेषेण प्रकीर्तितं यमोत्वेन च मानव वेदाकया कर्म अगाते च समया कामे प्रजाते च प्रयात्मजाः वाक्यमान्य सहोदय सुचे सकतमानसः सहस्रम्